ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालाम् पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालाम् पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। Please start. Arvind ji can start. Geeta ji followed by Geeta ji, then Shanta ji, Renuka ji, and finally Sonali. ॐ अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशैर्वरदां Kushau cha varadam. Not Kushai. बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां. What did you say? You said Kushai. I said Kushau. पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। ॐ अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। Next, Nana. Amma. Okay. Yes. अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। Next person. Is it Renuka ji or me? Renuka ji. Okay. ध्यानम् ॐ बन्धूककाञ्चन निभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। ॐ बन्धूककाञ्चन निभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। अथ नवमोऽध्यायः ध्यानम्। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः। ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां
पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणबिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणबिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणबिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणबिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बि- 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 बिभ्राण बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकल शकलाभरणं यस त्रिनेत्रम् शकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणबिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणबिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ॐ ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदान् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रमर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौचवरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच
ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ध्यानम् ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ॐ काञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दु शकलाभरणां त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशं वपुराश्रयामि ॐ राजोवाच अहम् अनिशं वपुः आश्रयामि. आश्रये, अहम् आश्रये. I meditate, I take refuge. Meditate, that would be proper. I meditate on the form of the Devi who is described as the karma, the object, all in the second cases. You can see, aham anisham, always. So always aham anisham ashrayami. Kam ashrayami, ambikam. And Ambika is defined here. So who is Bandhu Kakanchana Nibam Ruchira Kshamalam Pashankushau Varadam. Pashankusha, only two. That's why I said Pashankushau, not Pashankushai. Tritiya cannot be. It has to be Titiya. Object. Pashankushau Varadam Nijabagu Dandaihi Bibhranam Indu Shakala Abharanam Pranetram Mardhambikam Vapuhu. So I meditate on the form of the Devi, who is Ardha Ambika, of Ambika of Shiva. Trinetram, who has three eyes. Indu Shakala, Shakala is part. Indu Shakala is crescent moon. Abharanam, that she is wearing as an ornament. And also she is Bibranam Nijabagu Dandaihi, holding the Danda. Danda in her hand. And Pashankusho Varadam. She has the mudra. One is Pashankusha Varada. Varada is Varamudra. Varam Dadatiti Varada. Varadam. And Pasha Ankusha is one, and she holds Pasha, noose. Ankusha in the other hand. And Ruchira Akshamalam is Rudrakshamala, which is Ruchira, which is beautiful. And Bandhuka Kanchana Nibam, she is wearing, she is shining. Okay, she is Nibam is Sadrisham, shining like the Bandhuka flower, which is the golden color. So golden hue, golden complexion. She is shining. Tam aham ashrayami anusandadami dhyayami ityartaha. Then
chapter starts. Rajovacha. विचित्रमिदमाख्यातं भगवन् भवता मम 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 देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् विचित्रमिदमाख्यातं भगवन् भवता मम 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 देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् विचित्रमिदमाख्यातं भगवन् भगवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितं विचित्रमिदमाख्यातं भगवन् भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् हे भगवन् भवता मम for me idam akhyatam, the story which is you told, kasyaha devyaha charitam mahatmya, the great story which is raktabida
Raktabijavadashitam, Raktabijadasura, the killing of Raktabija, which the story which you told, it is Vichitram, it is Adbhutam, it is Aschariyam, Vichitram, wonderful. The Raja says, who is the Raja? Name of the Raja is Suratha, and Rishi is Medhas Rishi. Going back to the first chapter. Bhujaschechamyakam shrotum raktabije nipatite. Bhujaschechamyakam shrotum raktabije nipatite. भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते यश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते भूयश्चेच्छाम्यहं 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 श्रोतुं रक्तबीजे निपातिते चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः. चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः. चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते. चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः. भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुंभो यत्कर्म निशुम्भश्चातिकोपनः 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 चातिकोपनः, not chadi. Okay. தி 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 சாதி அதெல்லாம் சாதி கரெக்ட் சொல்லணும். भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुंभो यत्कर्म निशुंभश्चातिकोपनः
भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार शुम्भो यत्कर्म निशुम्भश्चातिकोपनः रक्तबीजे निपातिते शुम्भः अतिकोपनः निशुम्भः किं यत् कर्म चकार, what they did after the fall of the Raktabija. Tat aham shrotum ichchami, that I want to hear. So therefore Raja has, what did they do, the Shumba and Nishumba, after Raktabija was killed? That I want to listen. Please tell. Then Rishiruvacha. Rishiruvacha चकारकोपमतुलं रक्तबीजे निपातिते चकारकोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते चकारकोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते चकारकोपमतुलं रक्तबीजे निपातिते See, I'm giving the simple meaning of the shloka, not elaborating. Neither we don't have time, and also not referring to any the commentary on this simple meaning, because shlokas are simple. So instead of chanting the Devamatmi mechanically, if you know the meaning and imagine that all your inner enemies, Kama, Krodha, Lobha, Moha, Mada, Matsarya, all these are the asuras. So Devi is assisting you to kill them off. So that is the visualization. You have to visualize. So when you read a shloka and remember the meaning, then you become focused on the shloka. Just don't take it as a just mere story and all these are representing the killing of destruction of our mala, our dosha only. So in Vedanta we say Ragadvesha, but here in the form of different enemies. Ultimately it's Ragadvesha only. They are the source. So you have to visualize that Devi assisting you, helping you in killing. Because samsara is nothing but this alone. We fight with live in our own inner world and fight with our inner world. So you have to, when you chant, in Navaratri or any occasion, enjoy chanting, knowing the meaning, a simple meaning, if not in detail, not word by word meaning, not required. Instead of doing mechanically, do it like that. That's why it's giving a simple meaning. Okay. Second line. Shumbasuro nishumbascha hateshvanyeshu chahave. Shumbasuro nishumbascha hateshvanyeshu chahave. शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे
शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे शुम्भासुरौ निशुम्भश्च हतेष्वन्येषु चाहवे Ahave means battle. So, Ateshu Anyeshu Raktabije Nipatite Ateshu Anyeshu then Shumba Suraha Nishumba Shakara means they did what they did Atulam Kopam. They did angry. It means they got extremely angry when the other Asuras and Raktabija were killed. Simple meaning. You can, we know Sanskritam, you will easily understand the meaning of the shloka. So you see meaning and see the connection. So you will flow with the story. So that will help you to concentrate on the shloka, not any other distraction. Oh, did we chant the shloka? Full shloka. No, Sharanji. No, no. Shanti. No, we didn't. चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे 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 अन्यमानं महासैन्यं विलोक्यामर्षमुद्वगन् हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अन्यमानं महासैन्यं विलोक्याम् अर्षमुद्वहन् अन्यमानं महासैन्यं विलोक्याम् अर्षमुद्वहन् हन्यमानं महासैन्यं विलोक्यामश्वमुद्वहन् हन्यमानं महासैन्यं विलोक्यामश्वमुद्वहन् अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यथावन्न शुम्भोत्थ मुख्यया सुरसेनया
अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया। अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया। अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया। अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया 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 अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया। हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया। अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया हन्यमानं महासैन्यं विलोक्यामश्वमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया हन्यमानं महासैन्यं विलोक्यामश्वमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् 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 अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया महासैन्यं अन्यमानं विलोक्य, having seen, vilokya is drishtva, having seen the great army, Anyamanam destroyed. Amarsham udvagan, Amarsha is angry, he became angry. Then Abhyadavat Nishumbha, this chapter is Nishumbhavada. So then Nishumbha, he Abhyadavat means Davata ran forward, ran to fight. Mukhya Senaya Saha, along with this Mukhya Mukhya Asura Senaya, with the army of Asuras, he moved forward to fight. Tasyagratas prishte parshvayoscha mahasuraah. Tasyagratas prishte parshvayoscha mahasuraah. तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः। तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः
तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटा क्रुद्धा हन्तुम् देवीमुपाययुः सन्दष्टौष्टपुटा क्रुद्धा हन्तुम् देवीमुपाययुः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टपुटाः पुटाः क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः क्रुद्धा not क्रुद्धा क्रू क्रुद्धा क्रुद्धा क्रुद्धातु क्रुध्यति ओ fourth conjugation क्रुद्धा okay सन्तुष्टौष्टपुटा क्रुद्धा सन्दष्टौ not सन्तुष्ट सन्दष्टौ सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुम् देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीम् उपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीम् उपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटा क्रुद्धा हन्तुं देवीमुपाययुः तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुं देवीमुपाययुः
तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटाः क्रुद्धा हन्तुम् देवीमुपाययुः। अंतुम उपाययुः देवीं हंतुम उपाययुः यादातु उपपूर्वक they went near to kill Devi. Who? These asuraha mahasuraha, these asuras. Tasya agrataha, that is Vishumbhasya agrataha, in front of Vishumba, Prishtaha in his back, and on both sides Parshvayoho mahasuraha, who were angered, Kruddhaha, Sandashtau, that is a sign, the anger is shown, Sandashtaushta some dash is to bite, so biting their lips means that they are angry. They approached Devi to kill her. Ajagama Mahavirya Shumbhopi Swabhalairvrtaha. Ajagama Mahavirya Shumbhopi Swabhalairvrtaha. आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहंतुम चंडिकां कोपात् कृत्वा युद्धं तु मातृभिः. निहंतुम चंडिकां कोपात् कृत्वा युद्धं तु मातृभिः. निहन्तुं चण्डिकाकोपात् कृत्वा युद्धं तु मातृभिः निहन्तुं चण्डिकां कोपात् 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 कृत्वा युद्धं तु मातृभिः निहन्तुं चण्डिकान् कोपात् कृत्वा युद्धं तु मातृभिः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः. आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि
स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः राजगाममहावीर्यशुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाममहावीर्यशुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाममहावीर्यशुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः मातृभिः सह युद्धं कृत्वा महावीर्यः शुम्भः चण्डिकां निहन्तुं कोपात् स्वबलैर्वृतः आजगाम. Having fought with the other Matrikas, then to kill Chandika, he came with his Swabalai, means his army, surrounded by his army. This Mahavirya, the Shumba, also came to kill Chandika. ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः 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 शरवर्षमतीवोग्रं मेघयो रिववर्षतोः शरवर्षमतीवोग्रं मेघयोरिववर्षतोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः
शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धम् अतीवासीदेव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धम् अतीवासीदेव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततो युद्धमतीवासीद्देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः ततः देव्या सह शुम्भनिशुम्भयोः अतीव युद्धम् आसीत्. A terrible battle took place between Devi and Shumba and Shumba. And Megayoho Vashatoho Megayoho Iva Sharavarsham Ativogram Asit. And that took place like the rain from the rain clouds. Similarly, there were showering of arrows. The next shloka. Chichedastancharam stabhyam chandika swasharotkaraihi चिच्छेदास्ताञ्छरां स्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्चरां स्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्चरां स्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्चरां स्थाभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्चरां स्थाभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ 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 ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ
ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्तान् चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्तांच्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः चिच्छेदास् Mute your mic, Renukaji. yes sir चिच्छेदास्तांच्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्तांच्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्चरां स्थाभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्चरां स्थाभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ Sonalaji, Renukaji, you're on mute. Renukaji, yeah. Okay, you skip, you can talk, you can do. yeah sorry चिच्छेदास्तान् चरांस्ताभ्यां चण्डिका स्वशरोत्करैः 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 ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्चरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चिच्छेदास्ताञ्छरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ चण्डिका चिच्छेद स्वशरोत्करैः ताभ्यां, that is arrows sent by Shumba and Ashumba, ताभ्यां स्वशरोत्करैः by his arrows, Chandika chicheda, she cut. Then Shastraughaihi, by her group of Shastra, Asureshwaru Angeshu Tadayamasa. She did the Asuras, the parts, Angas of the body parts of the Asuras. With their Shastraughaihi, with their host of Shastra. Nishumbho Nishitam Khadgam Charma Chadaya Suprabham. Nishumbho Nishitam Khadgam Charma Chadaya Suprabham. निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम्
निशुम्भो निशितं खड्गं धर्मचादाय सुप्रभं निशुम्भो निशितं खड्गं धर्मचादाय सुप्रभम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभं निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् निशुम्भो निशितं खड्गं चादाय सुप्रभम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्निसिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भो निशितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहं देव्या वाहनमुत्तमम् निशुम्भः देव्याः उत्तमं वाहनं सिंहं मूर्ध्नि अताडयन् by his खड्ग and charma adaya suprabham charma adaya suprabham, there is shining. The khadga which is nishitam, sharp and which is shining, and the chada, charma chadaya is the shield, charma adaya, then he hit the head of the Devyaha Vagan, that is Simha. So he hit the lion on its head. Tadite Vagane Devi Kshura Tadite Vagane Devi Kshura Prenasi Muttamam
ताडिते वाहने देवि क्षुरप्रेणासि मुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् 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 निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेदचर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् ताडिते वाहने देवि क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद चर्म चाप्यष्टचन्द्रकम् So chicheda devi chicheda tadite vagane, that is Simha, the Vagana, when it is struck by Nishumbha, then Kshuraprenasi. Asi, Uttamam Asi, the sharp
sword. Nishumbasya Chicheda Devi Uttamam Asi Chicheda. She cut down the sharp weapon, the Nishumba's sword. And also the Ashtachandrakam Charmapi. Charma is a shield. Charma means skin, but here it is not the skin. The Charma is a shield which has Chandraka, 8 moons marked on it. But also she Chicheda, she cut. Okay, we'll stop here. Continue on Friday. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Hari Om Ji. Thank you, Sharanji. Thank you very much. ಧನ್ಯವಾದ ಶರಣ್ಜಿ.